पीताम्बरं करविराजितशङ्खचक्र कौमोदगी सरसि च करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालये श्रीमन्नारायणीयं दशकम्पट्टाभिषेकम् आलोक्यशैलवधरणादिरूपम् प्रभावमुच्चैस्तव गोपलोका विश्वेश्वरं तामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोतितो निर्गतितो निजाय वर्गाय ता तेन भव प्रभाव एषाम् बहुमानभार ततो ततोऽवमानोधिधतत्वबोध सुराधिराजः सह दिव्यगव्या उपेत्यतुष्टावत स नष्टगर्व स्पृष्ट्वा पदाब्जं मणिमौलिनाथे स्नेहस्नुतैस्त्वां सुरभिपयोभिः अभ्य अभृषिञ्जत् ऐरावतोबाहृत दिव्यगङ्गापथोऽभिरिन्द्रोऽपि च जातहर्ष जगत्त्रयेश त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाट नाकेऽपि वैकुण्ठपते पुलभ्यां श्रियं प्रपेदे प्रभावाद। कदाचिदन्तर्यमुनं प्रभाते स्नयन्पिता वारुणपुरुषेण नीतस्तमानेतुमगापुरीं त्वं तां वारुणीं कारणमर्त्यरूप ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यता तम् उपागतस्तत्क्षणमात्मगेहं पितावदच तच्चरिदं निजेभ्य हरिं विनिश्चित्य भवन्दमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् रसप्रवाह, दृष्ट्यान् स्फुरत्परानन्दरसप्रवाहप्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते करबदरवदेवं देवकृता कृत्रावतारे परपदमनवाप्यं परपदमन दर्शितं भक्तिभाजां तदिह पशुभरूपी त्वं हि साक्षात्परात्मा पवनपुरवासिन् पाहि मामा मयेभ्यो मा मयेभ्य ॐ नमो भगवते वासुदेवाय सर्वत्र गोविन्दनामसंकीर्तनं गोविन्द गोविन्द